ॐ श्रीरामचन्द्राय नमः श्रीरामपञ्चरत्नस्तोत्रं कञ्जातपत्राय तलोचनाय कर्णावतंसोज्वलकुण्डलाय कारुण्यपात्राय सुवंशजाय नमोस्तु रामाय सलक्ष्मणाय विद्युन्निभाम्बोदसुविग्रहाय विद्यादरैः संस्तुतसद्गुणाय वीरावताराय विरोधिहन्त्रे नमोऽस्तु रामाय सलक्ष्मणाय संसक्तदिव्यायुधकार्मुकाय समुद्रगर्वापहरायुधाय सुग्रीवमित्राय सुरारिहन्त्रे नमोऽस्तु रामाय सलक्ष्मणाय पीताम्बरालङ्कृतमध्यकाय पितामहेन्द्रामरवन्दिताय पित्रे स्वभक् तस्य जनस्य मात्रे नमोस्तु रामाय सलक्ष्मणाय नमो नमस्ते पूजिताय नमो नमस्ते नमो नमस्ते रघुवंशजाय नमोस्तु रामाय सलक्ष्मणाय मानि पञ्चरत्नानि त्रिसंयं यः नरः सर्वपापविनिर्मुक्तः सा याति परमां गतिम् इति श्रीरामपञ्चरत्नं सम्पूर्णम् ओम ओम श्री ओं नमः ओम श्री रामभद्राय नमः